दुर्गा सप्तशती अथ अष्टमोऽध्यायः अथ ध्यानम् ओम अरुणां करुणातरंगिताक्षीं धृतपाशाकुशबाणचापहस्तां अणिमादिभिरावृतां मयूखैरहमित्येव विभावये भवानी। ओम ऋषिरुवाच चंडे च निहते दैत्ये मुंडे च विनिपातिते बहुलेषु च सैन्येषु क्षयिते स्वसुरेश्वरः ततः कोपपराधीन चेताशुम्भ प्रतापवान् उद्योगं सर्वसैन्यानां दैत्यानामादिदेशः अद्य सर्वबलैर्दैत्या षडशीतिरुदायुधाः कम्बूनां चतुरशीतिर्निर्यान्तु स्वबलैर्वृताः कोटिवीर्याणि पञ्चाशदसुराणां कुलानि वै शतं कुलानि धौम्राणां निर्गच्छन्तु ममाज्ञया कालकादौरिदा मौर्या कालकेयास्तथा सुराः युद्धाय सज्जा निर्यान्तु आज्ञया त्वरिता मम इत्याज्ञाप्यासुरपतिः शुम्भो भैरवशासनः निर्जगाम महासैन्य सहस्रैर्बहुभिर्वृतः आयान्तं चण्डिका दृष्ट्वा तत्सैन्यमतिभीषणं ज्यासनैः पूरयामास धरणी गगनान्तरं ततः सिंहो महानाद मतीव कृतवान् नृप घण्टास्वनेन तन्नाद मम्बिका चोपबृंहयत् धनुर्जा सिंहघण्टानां नादापूरितदिङ्मुखा निनादैर्भिषणैर्काली जिज्ञे विस्तारितानना तं निनादमुपसृत्य दैत्यसैन्यश्चतुर्दिशं देवी सिंहस तथा काली सरोसै परिवारिताः इतस्मिन्नन्तरे भूप विनाशाय सुरद्विषां भवायामरसिंहाना मतिवीर्यबलान्विताः ब्रह्मेश गुहविष्णूनां तथेन्द्रस्य च शक्तयः शरीरेभ्यो विनिष्क्रम्य तद्रूपैश्चण्डिकां ययुः यस्य देवस्य यद्रूपं यथा भूषणवाहनं तद्वदेव हि तच्छक्ते रसुरान् युद्धुमाययौ अंशयुक्तविमानाग्रे साक्षसूत्रकमण्डलुः आयाता ब्रह्मणः शक्तिर्ब्रह्माणि सा विधीयते माहेश्वरी वृषारूढा त्रिशूलवरधारिणी महाहिब्बलया प्राप्ता चन्द्ररेखा विभूषणा कौमारी शक्तिहस्ता च मयूरवरवाहना युद्धमभ्याययौ दैत्या नम्बिका गुहरूपिणी तथैव वैष्णवी शक्तिर्गरुडोपरि संस्थिता शङ्खचक्रगदाशाङ्ग्र खड्गहस्ताभ्युपाययौ यज्ञवाराहमतुलं
रूपं व्याभिव्रतो हरेः शक्ति साप्याययौ तत्र वाराहीं बिव्रति तनुम्। नारसिंहे नृसिंहस्य बिव्रति सदृशं वपुः प्राप्ता तत्र सटाक्षेप क्षिप्तनक्षत्रसंहतिः। वज्रहस्ता तथैवैन्द्री गजराजोपरिस्थिता प्राप्ता सहस्रनयना यथा सकरस तथैव सा। ततः परिवृतस्ताभिः रेशानो देवशक्तिभिः अन्यन्तामसुराः शीघ्रं मम प्रीत्याः चण्डिकाम्। ततो देवी शरीरात्तु विनिष्क्रान्तातिभीषणा चण्डिका शक्तिरत्युग्रा शिवाशतनिनादिनी। सा चाह धूम्रजटिल मीसानमपराजिता दूतत्वं गच्छ भगवन् पार्श्वं शुम्भनिशुम्भयोः ब्रूहि शुम्भं निशुम्भं च दानवावति गर्वितौ। ये चान्ये दानवास्तत्र युद्धाय समुपस्थिताः त्रैलोक्यमिन्द्रो लभतां देवा सन्तु हविर्भुजः। यूयं प्रयात पातालं यदि जीवितुमिच्छथ बलावले पादथ चिद् भवन्तो युद्धकाङ्क्षिणः। तदा गच्छत तृप्यन्तो मच्छिवापिशिते नवः। यतो नियुक्तो दौत्येन तया देव्या शिवः स्वयं शिवदूतीति लोकेऽस्मिन् ततः साख्यातिमागता। तेऽपि श्रुत्वा वचो देव्या सर्वाख्यातं महासुराः अमरसा पूरिता जगमुर्यत्र कात्यायनी स्थिता। ततः प्रथममेवाग्रे सरसक्तृष्टिवृष्टिभिः बवर्षो रुद्धतामरसास्तां देवीमरारयः। सा च तान् प्रहितान् बाणान् स्थूलशक्ति परश्वदान् चिच्छेद लीलयाद्मात धनुर्मुक्तैर्महेशुभिः। तस्याग्रतस्तथा काली शूलपातबिदारितान् खट्वाङ्गः पोथितांश्चारीन् कुर्वती व्यचरत् तदा। कमण्डलुग्जलाक्षेप हतवीर्यान् हतौजसः ब्रह्माणे चाकरोत् शत्रून् येन येन स्म धावति। माहेश्वरी त्रिशूलेन तथा चक्रेण वैष्णवी दैत्यांजघानकौमारी तथा सकत्यातिकोपना ऐन्द्रीकुलिशपातेन शतशो दैत्यदानवाः। पीतुर्विदारिता पृथिव्यां रुधिरौघप्रवर्षिणः। तुण्डप्रहारविध्वस्ता दंष्ट्राग्रक्षतवक्षशः वाराहमूर्त्यां न्यपतं चक्रेण च विदारिताः। नखैर्विदारितांश्चास्न्यान् भक्षयन्ति महासुरान्। नखैर्विदारितांश्चान्यान् भक्षयन्ति महासुरान्। नारसिंही च चाराजौ नादापूर्णदिगम्बरा चण्डाट्टहासैरसुरा शिवदूत्यभिदूषिताः। पेतु पृथिव्यां पतितां तां सखादाथ सा तदा।
इति मातृगणं क्रुद्धं मर्दयन्तं महासुरान् दृष्ट्वाभ्युपायैर्विविधैर्निसुरदेवारिसैनिकाः पलायन परान् दृष्ट्वा दैत्यान् मातृगणार्दितान् युद्धमभ्याययौ क्रुद्धो रक्तबीजो महासुरः रक्तबिन्दुर्यदा भूमौ पतत्यस्य शरीरतः समुत्पतति मेदिन्यां तत्प्रमाणस्तदासुरः युयुधे स गदा पाणी रिन्द्रशक्त्या महासुरः ततश्चैन्द्री स्वभज्रेण रक्तबीजमताडयत् कुलिशेनाहतस्याशु बहुसुस्रावशोडितं समुत्तस्तुस्ततो योधास्तद्रूपास्तत्पराक्रमाः यावन्तः पतितास्तस्य शरीराद्रक्तबिन्दवः तावन्तः पुरुषा जातास्तद्वीर्यबलविक्रमाः ते चापि युयुधुस्तत्र पुरुषा रक्तसम्भवाः समं मातृभिरत्युग्र शस्त्रपातातिभीषणम् पुनश्च वज्रपातेन क्षतमस्य शिरो यदा ववाह रक्तं पुरुषास्ततो जाता सहस्रशः वैष्णवे समरे चैनं चक्रेणाभिजघानः गदया ताडयामास ऐन्द्रीतमसुरेश्वरम् वैषवी चक्रभिन्नस्य रुधिरस्त्रावसम्भवैः सहस्रसो जगद्व्याप्तं तत्प्रमाणैर्महासुरैः सकृत्या जघानकौमारी वाराही च तथासिना माहेश्वरी त्रिशूलेन रक्तबीजं महासुरम् स चापि गदया दैत्यः सर्वा एवाहनत् पृथक् मातृः कोपसमाविष्टो रक्तबीजो महासुरः तस्याः तस्य बहुधा शक्तिशूलादिभिर्भुवि पपातयो वैरक्तौघस्तेन संच्छतशोऽसुराः पपातयो वैरक्तोघस्तेन संच्छतशोऽसुराः तैश्चासुरा सृक्षम्भूतै रसुरै सकलं जगत् व्याप्तमासीत् ततो देवा भयमा जगमुरुत्तमम् तान् विषण्णान् सुरान् दृष्ट्वा चण्डिका प्राह सत्वरा उवाच कालीं चामुण्डे विस्तीर्णं वदनं कुरु मत्स्रपातसम्भूतान् रक्तबिन्दून् महासुरान् रक्तबिन्दो प्रतीच्छत्वं वक्त्रेणानेन वेगिना भक्षयन्ति चररणे तदुत्पन्नान् महासुरान् एवमेष क्षयं दैत्यः क्षीणरक्तो गमिष्यति भक्षमाणास्त्वया चोग्रा न चोत्पत्स्यन्ति चापरे इत्युक्ता तां ततो देवी शूलेनाभिजगानतम् इत्युक्त्वा तां ततो देवी शूलेनाभिजगानतम् मुखेन काली जगृहे रक्तबीजस्य सोडितं ततो सावजघानाथ गदया तत्र चण्डिकां न चास्या वेदनां चक्रे
गदा पातोल्पिकामपि तस्याः तस्य देहात्तु बहुशुश्रावसोडितं यतस्ततस्तद्वक्त्रेण चामुण्डा सम्प्रतीक्षति मुखे समुद्गता येस्य रक्तपातान्महासुराः तां सखादाथ चामुण्डा पपौ तस्य च शोडितं देवी शूलेन वज्रेण बाणैरसिभिरीष्टिभिः जघान रक्तबीजं तं चामुण्डापीतशोडितं सपपातमहीपृष्ठे शस्त्रसङ्घसमाहतः निरक्तश्च महीपाल रक्तबीजो महासुरः ततस्ते हर्षमतुल मबापुस्त्रिदशा नृप तेषा मातृगणो जातो न नर्ता श्रृङ्मदोद्धतः तेषां मातृगणो जातो न नर्ता श्रृङ्मदोद्धतः तेषां मातृगणो जातो न नर्ता श्रृङ्मदोद्धतः ॐ जय जय श्री मार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी महात्मे रक्तबीजवधो नाम अष्टमोऽध्यायः अथ नवमोऽध्यायः अथ ध्यानम् ॐ बन्धुककाञ्चननिभं रुचिराक्षमालां पाशाङ्कुशौचवरदां निजबाहुदण्डैः बिभ्राणमिन्दुशकलाभरणं त्रिनेत्र मर्धाम्बिकेशमनिशं वपुराश्रयामि ॐ राजोवाच विचित्रमिदमाख्यातं भगवन् भवता मम दिव्याश्चरितमाहात्म्यं रक्तबीजबधाश्रितम् भूयश्चेच्छाम्यहं श्रोतुं रक्तबीजे निपातिते चकार शुम्भो यत्कर्म निशुम्भश्चातिकोपनः ऋषिरुवाच चकारः कोपमतुलं रक्तबीजे निपातिते शुम्भासुरो निशुम्भश्च हते स्वन्नेषु चाहवे हन्यमानं महासैन्यं विलोक्यामर्षमुद्वहन् अभ्यधावन्निशुम्भोऽथ मुख्यया सुरसेनया तस्याग्रतस्तथा पृष्ठे पार्श्वयोश्च महासुराः सन्दष्टौष्टपुटाः क्रुद्धा हन्तुं देवीमुपाययुः आजगाम महावीर्यः शुम्भोऽपि स्वबलैर्वृतः निहन्तुं चण्डिकां कोपात् कृत्वा युद्धं तु मातृभिः ततो युद्धमतीवासीद् देव्या शुम्भनिशुम्भयोः सारवर्षमतीवोग्रं मेघयोरिव वर्षतो शरवर्षमतीवोग्रं मेघयोरिव वर्षतोः चिच्छेदांस्तांश्चरांस्ताभ्यां चण्डिकां श्वक्षरोत्करैः ताडयामास चाङ्गेषु शस्त्रौघैरसुरेश्वरौ निशुम्भो निशितं खड्गं चर्मचादाय सुप्रभम् अताडयन्मूर्ध्नि सिंहं देव्यावाहनमुत्तमम्
ताड़िते वाहने देवी क्षुरा प्रेडासी मुत्तमम् निसंभस्या सुचित छेद चर्म चाप्यष्ट चंद्रकम् छिन्ने चर्मणि खड्गे च शक्तिम चिक्षेपसो सुरः तामप्यस्य द्विधा चक्रे चक्रेणाभिमुखागताम् कोपाद्मातो निशुम्भोऽथ शूलं जगराह दानवः आयान्तं मुष्टिपातेन देवी तच्चाप्यचूर्णयत् आविद्याथ गदां सोऽपि चिक्षेपः चण्डिकां प्रति सापि देव्या त्रिशूलेन भिन्वा भस्मत्वमागता ततः परसुहस्तं तम् आयान्तं दैत्यपुङ्गवम् आहत्य देवी बाणौघै रपातयत भूतले तस्मिन्निपतिते भूमौ निशुम्भे भीमविक्रमे भ्रातर्यतीव संक्रुद्ध प्रययौ हन्तुमम्बिकां सरथस्थस्तथात्युच्चैर्गृहीत परमायुधै बुधैरष्टाभिरतुलैर्व्याप्याशेषं बभौ नवः तमायान्तं समालोक्य देवी शङ्खमबाधयत् ज्यासवदंश्चापि धनुषस्य चकारातीव दुःसहम् पूरयामास ककुभो निजघण्टास्वनेन च समस्तदैत्यसैन्यानां तेजोवधविधायिना ततः सिंहो महानादैस्त्याजितेव महामदैः पूरयामास गगनं गां तथैव दिशो दश ततः काली समुत्पत्य गगनं क्ष्मामताडयत् कराभ्यां तन्निनादेन प्राक्स्वनास्ते तिरोहिताः अट्टाट्टहासमशिवं शिवदूते चकारः तैः सवदैरसुरास्त्रेषु शुम्भः कोपं परं ययौ दुरात्मंस्तिष्ठतिष्ठेति व्याजहाराम्बिका यदा तदा जयेत्यभिहितं देवैराकाशसंस्थितैः शुम्भेनागत्य या सकतिर्मुक्ता ज्वालातिभीषणा आयान्ति बह्निकूटाभा सा निरस्ता महोल्कया सिंहनादेन शुम्भस्य व्याप्तं लोकत्रयान्तरं निर्घातनीश्वनो घोरो जितवानवनीपते शुम्भमुक्ताञ्छरान् देवी शुम्भस्तत्प्रहिताञ्छरान् चिच्छेद श्वशुरैरग्रै शतशोथ सहस्रशः चिच्छेद श्वशरैरुग्रै शतशोथ सहस्रशः ततः सा चण्डिका क्रुद्धा शूलेनाभिजघानतं सतदाभिहतो भूमौ मूर्छितो निपपातः ततो निशुम्भः सम्प्राप्य चेतनामातकार्मुकः आजघानशरैर्देवीं कालीं केसरिणं तथा पुनश्च कृत्वा बाहूनाम् अयुतं धनुजेश्वरः चक्रायुधेन दितिदस्
छादयामास चण्डिकां ततो भगवती क्रुद्धा दुर्गा दुर्गार्तिनाशिनी चिच्छेदत्तानि चक्राणि श्वशरैः सायकां सतान् ततो निशुम्भो वेगेन गदामादाय चण्डिकाम् अभ्यधावत वै हन्तुं दैत्यसेना समावृतः तस्या पतत एवाशु गदां चिच्छेद चण्डिका खड्गेन हितधारेण सचशूलं समाददे शूलहस्तं समायान्तं निशम्भः ममरार्दनं हृदि विव्याधशूलेन वेगाविद्धेन चण्डिका भिन्नस्य तस्य शूलेन हृदयान्निःसृतो परः महाबलो महावीर्यस्तिष्ठेति पुरुषो वदन् तस्य निष्क्रामतो देवी प्रहस्य स्वनवत् ततः शिरश्चिच्छेदखड्गेन ततो सावपतद् भुवि ततः सिंहश्चखादुग्रं द्रंष्ट्राक्षुण्डक्षिरोधरान् असुरांस्तां तथा काली शिवदूते तथा परान् कौमारी शक्तिनिर्भिन्ना केचिन्नेषुर्महासुरा ब्रह्माणि मन्त्रभूतेन तोयेनानि निराकृताः माहेश्वरी त्रिशूलेन भिन्नापेतुस्तथा परे वाराही तुण्डघातेन केचिच्चूडीकृता भुवि खण्डं खण्डं च चक्रेण वैष्णव्यदानवाकृता वज्रेण चैन्द्रिहस्ताग्र विमुक्तेन तथा परे केचिद्विनेशुरसुराः केचिन्नष्टा महाहवात् भक्षिताश्चा परे काली शिवदूती मृगाधिपैः केचिद्विनेशुरसुराः केचिन्नष्टा महाहवात् भक्षिताश्चा परे काली शिवदूती मृगाधिपैः भक्षिताश्च परे काली शिवदूती मृगाधिपैः ॐ जय जय श्री मार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी महात्मे निशुम्भवधो नाम नवमो विश्रामः ॐ श्री महाकाली महालक्ष्मी महासरस्वती स्वरूपिणी पराम्बा भगवती दुर्गा दिव्यै नमो नमः।